भवति यदनुभावात् एडमोकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। नमस्सभायै सभापतिभ्यश्च। सम्मान्याः मंचस्थाः विद्वद्वरेण्याः, अस्य सम्मेलनस्य यशस्वितायै अहर्निशं श्रमं विधाय आतिथ्यं ये दत्तवन्तः तत्तादृशानाम् अस्माकं हृदयबन्धूनां नेपालदेशस्य समेषामपि संस्कृतबन्धूनां वयं सर्वदा कृतज्ञताम् अर्पयामः, धन्यवादांश्च वितरामः। नेपालस्य अस्माकं सम्बन्धः बहु प्राचीनः। अयोध्याधिपतेः श्रीरामचन्द्रस्य श्वशुरगृहमिदं, मातुः सीतायाः मातृगृहं। मन्ये भारतदेशात् एकेपि समागताः तेषां श्वशुरगृहं पुरुषाणां, स्त्रीणां मातृगृहम्। अतः यथा रामस्य भगवतः श्रीरामचन्द्रस्य श्वशुरगृहनिवासः तथा अस्माकं श्वशुरगृहनिवासः आसीत्, स्त्रीणां तु मातृगृहनिवासः आसीत्। अतः अस्माकम् अत्र आतिथ्यं नासीत्, अपि तु स्वगृहे सुखेन दिनत्रयं दिनचतुष्टयं दिनपञ्चकं वासः आसीत्। यतः अत्रत्यानां विशिष्य नेपालसंस्कृत विश्वविद्यालयस्य कुलपतिसहितानां समेषाम् आचार्याणां तथा जयतु संस्थायाः तदनुबन्धिनां च समेषाम् अहं पुनरेकवारं ससन्तोषं धन्यवादान् वितरामि। अद्य प्रातः मया भगवतः कैलासाधीश्वरस्य दर्शनं कृतम्, आकाशदर्शनं विहितं। तत्र इयं भूमिः न केवलं रमणीया, अपि तु देवानाम् इयं भूमिः। तादृशं दैवत्वं, देवतास्वरूपम् अहं सर्वेषु अत्रत्येषु जनेषु पश्यामि, अत्रत्य प्रजासु पश्यामि। तत्र भूमेः अयं कश्चन गुणः। अत्र महती परम्परा या अनुवर्तते सा परसहस्रवर्षेभ्यः अन्यैः अनाक्रान्ता इयं भूमिः। अतः अत्र सर्वथैव प्रकृतिः रक्षिता, भाषा रक्षिता, धर्मो रक्षितः, संस्कृतिः रक्षिता, संस्कारश्च रक्षितः, ज्ञानञ्च परिरक्षितम्। अतः 50 वर्षेभ्यः निरन्तरं प्रचलमाना इयम् अन्ताराष्ट्रिया संसत् चिरात् अस्यां भूमौ सुसम्पन्ना इति अस्याः संसदः इदं वैशिष्ट्यमिति अहं चिन्तयामि। यस्मात् तत्र प्रदेशात्, यस्मात् हिमालयात् गंगा समुत्पन्ना, तादृशी इयं भूमिः हिमालय भूमिः, यत्र भगवान् स्वयं कैलासाधिपतिः एवं संस्कृतगंगापि। अत्र ज्ञानं मातृकारूपेण अधुनापि अत्यन्तं प्राचीनाः मातृकाः सन्ति, मातृकारूपेणापि ज्ञानम् अत्यन्तं सुरक्षितमस्ति। अतः अत्रत्य ये च विद्वांसः बाह्यदेशेभ्यः समायाताः, अस्माभिः अस्य देशस्य सम्बन्धः सदा रक्षणीयः। किं कारणम्? अत्र यज्ञानं गृहीत्वा, यत् प्राचीनं ज्ञानं गृहीत्वा वयम् अस्माकम् अध्ययन व्यवस्थां सञ्चालयामः, तादृशस्य ज्ञानस्य
मूलस्रोतः अत्र विद्यते, अत्यन्तं प्राचीनं स्रोतः अत्र विद्यते। अतः अस्य प्रदेशस्य सम्बन्धः अस्माभिः एकवारं केवलं सम्मेलनम् आगतं, सम्मेलने वयं समायाताः इति न, अपि तु भविष्यकालीनाः अध्येतारश्छात्राः अत्र प्रतिवर्षम् आगत्य काञ्चित् मातृकां गृहीत्वा अन्ये अग्रे विद्यां प्रसारयेयुः इति दृष्ट्या महत् कार्यं करणीयं वर्तते। अतः मन्ये अहम् अस्माकम् अग्रिमयात्रायाः मूलद्रव्यम् अत्र समुपलभ्यते इति हेतोः नेपालदेशस्य वैशिष्ट्यं वयं पश्यामः। अस्मिन् सम्मेलने यद्यपि नैकानि अत्र विघ्नानि भवन्ति, तत्र कालः एव कारणं। तत्र नानाकारणैः कश्चित् शुभे संकल्पे विघ्नाः समायान्ति, परन्तु तादृशेषु विघ्नेषु विघ्नपर्वतेषु सत्स्वपि यथा संकल्पः, दृढ़ संकल्पः न विहतः, तथा अस्माकम् आचार्यैः काशीनाथ न्योपाने महाभागैः तदनुबन्धिभिः सर्वैः सम्भूय अग्रे पदं निहितम्। अत्र ये च समायाताः ते कदाचित् नावगच्छन्ति, न जानन्त्यपि, आयोजकस्य क्लेशान् ते न जानन्ति। आयोजकानां कश्चन तत्र श्रमः भवति, स च श्रमः तत्र परिहृतो भवति यदि आपरितोषात् विदुषां न साधु मन्ये प्रयोगविज्ञानम् इतिवत् इदं सम्मेलनं तदैव सार्थकं भवति भवन्तः सर्वे परितुष्टाश्चेत्। अतः परितोषस्य चिह्नं भवन्तः करताडनैः कुर्वन्तु इति अहं कथयामि। अयञ्च अस्माकं समेषां परितोषः तेषां श्रमं परिहरति इति अहं चिन्तयामि। अस्य सम्मेलनस्य किं वैशिष्ट्यं? यद्यपि बहूनि सम्मेलनानि अस्माभिः अवलोकितानि, आचार्यैः इदानीं प्रायशः भवद्भिः न सर्वाण्यपि सम्मेलनानि दृष्टानि, अपि तु दशाधिकानि सम्मेलनानि भवद्भिः दृष्टानि इति मन्ये। भवद्भिः अधिकम्, इतोप्यधिकं बहुषु सम्मेलनेषु तैः प्रतिसम्मेलनं तैः किञ्चित् काव्यं लिखितम्। अस्माकं संस्मरणिकायां तैः लिखितं किञ्चित् पद्यजातं प्रकाशितं वर्तते। एवं तैः ते च अत्र अत्यन्तम् अस्मासु सम्मेलन सदस्येषु अत्यन्तं वृद्धाः ते एव सन्ति। तत् साक्षिकानि सर्वाणि सम्मेलनानि अभूवन्। प्रत्येकं देशस्य किञ्चित् वैशिष्ट्यं भवति। मन्ये अहं तुलना न करणीया, कस्यापि केनापि सह तुलना न करणीया। अस्य सम्मेलनस्य किञ्चित् वैशिष्ट्यमस्ति। अत्र प्रकृतिरस्ति, रसमयं भोजनं, तत्र भगवतः पशुपतेः सन्निधानम्, एवञ्च पावित्र्यादिकम् अन्यत्र नोपलभ्यते। एतादृशं पवित्रता, एतादृशी पवित्रता, एतादृशं किञ्चित् रसमय भोजनम्, एतादृशी प्रकृतिः अन्यत्र नोपलभ्यते। अतः एतत् सर्वम् अस्माभिः द्रष्टव्यं। सम्मेलने केवलं what we bring is not important, what we receive and what we take is also important. Most of the conferences people would think that we are here to present something. No, you are here to receive something. So we are कदाचित् अहं प्रकृतिं पश्यामि, अद्य हिमालयं दृष्ट्वा मम अहङ्कारः गतः। We should see that अत्र ज्ञानरः, अत्र विद्वांसः कति विनयशीलाः विद्वांसः। प्रत्येकं शास्त्रे विद्वांसः सन्तोपि कथं विनयेन अवर्तन्त, एतद् अस्माभिः नेतव्यम्, एतद् अस्माभिः गृहीत्वा नेतव्यम्। अतः I think that in the conferences most of the times we look at academic rigor. Yes, it is very important. I always admire academic rigor, but at the same time, if at all we want to take the younger generation forward, we should also imbibe the Sanskrit culture. It is not only the academic rigor. Along with the academic rigor, we should also take the Sanskrit culture in our life. Today, we are so happy that we participated in this great conference happened in Nepal, and you have really created Professor Kashinathji and others. So thank you so much. And we are taking so beautiful memories with us. So we are
we are enriched. We are not giving to the conference, we are taking from the conference. We are receiving something and we take it in our heart, in our mind, in our lifetime. And these beautiful memories will enrich us, they will inspire us for the future. And one more thing I want to add, with all humble submission, many times people told that Central Sanskrit University has supported. I really tell you, it is really, really Maitri Bhavena Bharata Nepalayoho Sauhardasya Kinchit Alpam Pratikamitat. Etat kimapi adhikam nasti. Kevalam Sauharda Bhavaha. Vayam Nepale yatkimapi jayate. Vayam atra smaha. Agrima Paryaye Bharate Sammelam jayate. Nepalasya sarve asmakam mitrani tatra bhavanti. Etat bandhutva matram. Na kimapanyat. पुनश्च अन्ते अस्मिन् सम्मेलने केचन विशेषाः संवृत्ताः तत्र अयम् एको विशेषः अहं चिन्तयामि प्रथमवारं महिला वाक्यार्थगोष्ठी अत्र समायोजिता यत्र बालिकाः ज्येष्ठाश्च महिलाः भारते नारी विद्या प्रवृत्तिः नारी शिक्षा विषये स्वामी दयानन्देन यदा च आरभ्य नारी शिक्षा विषये आग्रहः कृतः तस्य परिणामरूपेण शास्त्राभ्यासे कथम अस्माकं शिक्षा व्यवस्था प्रवर्तते इत्यत्र उदाहरणरूपेण अत्र महिला शास्त्रार्थ गोष्ठी अपि अस्माभिः प्रवर्तिता रसमयं काव्यसम्मेलनम् एवं किं नास्ति अहो भाग्यं धन्यवादाः. Thank you, Vice Chancellor, for your wonderful speech. Without your support, the conference would not have been possible, so we are eternally grateful for your support, and your presence honors us.